Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Jai Shri Shri Krishna Janmashtami Mahotsav ki, Srila Prabhupada ki, Srila Gurudev ki, Jai Gaura Premanande. So we are starting a very important journey now, because now that we have had the cultural programs, we come to the Janmashtami proper. And this is where we are very fortunate to be able to take darshan of Sri Sri Radha Madan Mohan Ji, and we can actually take darshan of their Abhishek. Now traditionally, in Vedic Shastras, we will have to start chanting Brahma Samhita, and that is what we will be doing. So we'll be playing the recording of Brahma Samhita, and I would encourage devotees and all of you who are here, if you know the chanting, please join in. Now the moment Brahma Samhita finishes, we have a team of dedicated devotees from the Jurong congregation. They will lead us in the chanting of the holy names, and they're all here. So for the next 2 hours, 2.5 hours before the birth of the Supreme Lord, my humble request to all of you is, keep the energy going. The more we chant, the more enthusiastic we are, the more blissful that moment when Krishna appears in this world will actually become. So if you're ready, we'll start with Brahma Samhita and then continue with the chanting of the holy names. Hare Krishna. सच्चिदानंद विग्रह अनादिरादे गोविंद सर्वकारण कारण चिंतामणि प्रकर सर्व सुकल्प दीक्षा लक्षावृतेषु सुरधीर विपालयन्तम् लक्ष्मी सहस्र शतसंभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुं वनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसर्वनमाल्यवंशी रत्नाङ्गदं प्रणयते कलाविलासं श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पन्थास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसिन्यविचिन्त्य तत्ते गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्चक्तिरस्ति जगदण्डचयाय ग्रन्था अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजस्तथैव सम्प्राप्य रूपमहिमासनय
सुप्तयमेव निगमं प्रतितर्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्युरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठा नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत्परमपुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभा प्रभवतो जगदण्डकोटिः कोटिस्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायादियस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषयवेदविकायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मकया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलाहितेन भुवनानि जयत्यजश्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेशहरिधामसुतेषु तेषु ते प्रभावनिचया विदिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थिति प्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि विभन्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधिविकारविशेषयोगा सञ्जायते न हि ततः पृथगस्ति हेतोः यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव हृदशान्तरमभ्युपेत्य दीपायते विरुद्धहेतुसमानधर्मा यस्तागरेव निज विष्णुदया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगः निद्रामनन्दजगदण्डसरोमकूपः आधारशक्तिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकविश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथा विष्णुर्महान् सहितयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथा सकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भः वन्दे
जनः